भगवते वासुदेवाय। कृष्णं नारायणं वन्दे, कृष्णं वन्दे व्रजप्रियम्, कृष्णं द्वैपायनं वन्दे, कृष्णं वन्दे पृथासुतम्। नमो नमः। श्रीमद्भागवत महापुराणस्य अध्ययनार्थम् अस्मिन् उपक्रमे भवतां हार्दं स्वागतम्। गतपाठे वयं नवमं, दशमं, एकादशं, द्वादशं च श्लोकं पठितवन्तः। अस्मिन् पाठे त्रयोदशं, चतुर्दशं, पञ्चदशं, षोडशं च श्लोकं पठिष्यामः। कलिना सदृशः कोऽपि युगो नास्ति वरानने, तस्मिंस्त्वां स्थापयिष्यामि गेहे गेहे जने जने। अन्यधर्मास्तिरस्कृत्य पुरस्कृत्य महोत्सवान्, तदा नाहं हरेर्दासो लोके त्वां न प्रवर्तये। पदच्छेदः। कलिना सदृशः कः अपि युगः न अस्ति वरानने, तस्मिन् त्वां स्थापयिष्यामि गेहे गेहे जने जने। अन्यधर्मान् तिरस्कृत्य पुरस्कृत्य महोत्सवान्, तदा न अहं हरेः दासः लोके त्वां न प्रवर्तये। पदपरिचयः भावार्थः च। कलिना इति इकारान्त पुंलिङ्गस्य कलि इति शब्दस्य तृतीया विभक्तेः एकवचनान्तं रूपं कलियुगेन इति भावः। सदृशः इति अकारान्त पुंलिङ्गस्य सदृश इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं समः इति भावः। कः इति सर्वनाम्नः मकारान्त पुंलिङ्गस्य किम् इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं कश्चिदपि इति भावः। युगः इति अकारान्त पुंलिङ्गस्य युग इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं युगः इति भावः। अस्ति इति असंभुवि इति परस्मैपदिनः धातोः कर्तरि लट्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपं वर्तते इति भावः। वरानने इति आकारान्त स्त्रीलिङ्गस्य वरानना इति शब्दस्य सम्बोधन प्रथमा विभक्तेः एकवचनान्तं रूपं हे सुमुखि इति भावः। तस्मिन् इति सर्वनाम्नः दकारान्त पुंलिङ्गस्य तद् इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं रूपं तस्मिन् युगे इति भावः। त्वाम् इति सर्वनाम्नः दकारान्त स्त्रीलिङ्गस्य युष्मद् इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं भवतीम् इति भावः। स्थापयिष्यामि इति ष्ठागतिनिवृत्तौ इति परस्मैपदिनः धातोः कर्तरि णिजन्ते लृट्लकारस्य उत्तमपुरुषस्य एकवचनान्तं रूपं स्थापितां करिष्यामि इति भावः। गेहे इति अकारान्त नपुंसकलिङ्गस्य गेह इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं रूपं प्रत्येकं गृहे इति भावः। जने इति अकारान्त पुंलिङ्गस्य जन इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं
रूपं प्रत्येकमपि जनस्य हृदये इति भावः। अन्यधर्मान् इति अकारान्तपुंलिङ्गस्य अन्यधर्म इति शब्दस्य द्वितीया विभक्तेः बहुवचनान्तं रूपम् अन्यान् सर्वान् धर्मान् इति भावः। तिरस्कृत्य इति कृदन्तम् अव्ययम् तिरस्कारं कृत्वा इति भावः। पुरस्कृत्य इति कृदन्तम् अव्ययम् पुरतः कृत्वा इति भावः। महोत्सवान् इति अकारान्तपुंलिङ्गस्य महोत्सव इति शब्दस्य द्वितीया विभक्तेः बहुवचनान्तं रूपं भक्तिविषयकान् महोत्सवान् इति भावः। तदा इति अव्ययम् तस्मिन् समये इति भावः। अहम् इति सर्वनाम्नः दकारान्तपुंलिङ्गस्य अस्मद् इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपम् अहं देवर्षिः नारदः इति भावः। हरेः इति इकारान्तपुंलिङ्गस्य हरि इति शब्दस्य षष्ठी विभक्तेः एकवचनान्तं रूपं भगवतः श्रीहरेः इति भावः। दासः इति अकारान्तपुंलिङ्गस्य दास इति शब्दस्य प्रथमा विभक्तेः एकवचनान्तं रूपं परिचारकः इति भावः। लोके इति अकारान्तपुंलिङ्गस्य लोक इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं रूपम् अस्मिन् संसारे इति भावः। प्रवर्तये इति प्र उपसर्गपूर्वकस्य वृतुं वर्तने इति आत्मनेपदिनः धातोः कर्तरि णिजन्ते लट्लकारस्य उत्तमपुरुषस्य एकवचनान्तं रूपं प्रवर्तितां करिष्यामि इति भावः। अन्वयः वरानने कलिना सदृशः कोऽपि युगः नास्ति। तस्मिन् त्वां गेहे गेहे जने जने च स्थापयिष्यामि। अन्यधर्मान् तिरस्कृत्य महोत्सवान् पुरस्कृत्य च यदि लोके त्वां न प्रवर्तये तदा अहं हरेः दासः न। भावार्थः हे सुमुखि कलिना सदृशः कश्चिदपि युगः नास्ति। अस्मिन् युगे अहं त्वां गृहे गृहे अपि च प्रत्येकं मनुष्यस्य हृदये स्थापयिष्यामि। अन्यान् सर्वान् धर्मान् तिरस्कृत्य भक्तिविषयकान् महोत्सवान् पुरस्कृत्य च यदि अहं लोके तव प्रचारं कर्तुं न शक्ष्यामि तर्हि अहं भगवतः श्रीहरेः दासः नास्मि। भावार्थ हे सुमुखी कलि के समान कोई भी युग नहीं है। इस युग में मैं तुम्हें घर घर एवं प्रत्येक मनुष्य के हृदय में स्थापित कर दूंगा। अन्य सभी धर्मों को तिरस्कृत करके और भक्ति विषयक महोत्सव को आगे करके यदि मैं लोक में तुम्हारा प्रचार नहीं किया तो मैं श्री हरि का दास नहीं। त्वदन्विताश्च ये जीवा भविष्यन्ति कलाविह पापिनोऽपि गमिष्यन्ति निर्भयं कृष्णमन्दिरम्। येषां चित्ते वसेद्भक्तिः सर्वदा प्रेमरूपिणी न ते पश्यन्ति कीनाशं स्वप्नेऽप्यमलमूर्तयः। पदच्छेदः त्वदन्विताः च ये जीवाः भविष्यन्ति कलौ इह पापिनः अपि गमिष्यन्ति निर्भयं कृष्णमन्दिरं। येषां चित्ते वसेद् भक्तिः सर्वदा प्रेमरूपिणी न ते पश्यन्ति कीनाशं स्वप्ने अपि अमलमूर्तयः। पदपरिचयः
भावार्थः च त्वदन्विताः इति हकारान्तपुंलिङ्गस्य त्वदन्वित इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपं भक्तिभावेन युक्ताः इति भावः। ये इति सर्वनाम्नः दकारान्तपुंलिङ्गस्य यद् इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपं ये जनाः इति भावः। जीवाः इति अकारान्तपुंलिङ्गस्य जीव इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपं प्राणिनः इति भावः। भविष्यन्ति इति भूसत्तायाम् इति परस्मैपदिनः धातोः कर्तरि लृट्लकारस्य प्रथमपुरुषस्य बहुवचनान्तं रूपं भविष्यन्ति इति भावः। कलौ इति इकारान्तपुंलिङ्गस्य कलि इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं रूपं कलियुगे इति भावः। इह इति अव्ययम् अस्मिन् समये इति भावः। पापिनः इति नकारान्तपुंलिङ्गस्य पापिन् इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपं पापयुक्ताः जनाः इति भावः। गमिष्यन्ति इति गम्नृगतौ इति परस्मैपदिनः धातोः कर्तरि लृट्लकारस्य प्रथमपुरुषस्य बहुवचनान्तं रूपं यास्यन्ति इति भावः। निर्भयम् इति अकारान्तनपुंसकलिङ्गस्य निर्भय इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं भयरहितम् इति भावः। कृष्णमन्दिरम् इति अकारान्तनपुंसकलिङ्गस्य कृष्णमन्दिर इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं भगवतः श्रीकृष्णस्य धाम इति भावः। येषाम् इति सर्वनाम्नः दकारान्तपुंलिङ्गस्य यद् इति शब्दस्य षष्ठी विभक्तेः बहुवचनान्तं रूपं येषां प्राणिनाम् इति भावः। चित्ते इति अकारान्तनपुंसकलिङ्गस्य चित्त इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं रूपं हृदये इति भावः। वसेत् इति वसनिवासे इति परस्मैपदिनः धातोः कर्तरि विधिलिङ्लकारस्य प्रथमपुरुषस्य एकवचनान्तं रूपं वासं कुर्यात् इति भावः। भक्तिः इति इकारान्तस्त्रीलिङ्गस्य भक्ति इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपं देवी भक्तिः इति भावः। सर्वदा इति अव्ययम् निरन्तरम् इति भावः। प्रेमरूपिणी इति ईकारान्तस्त्रीलिङ्गस्य प्रेमरूपिणी इति शब्दस्य प्रथमाविभक्तेः एकवचनान्तं रूपं प्रेमस्वरूपा इति भावः। ते इति सर्वनाम्नः दकारान्तपुंलिङ्गस्य तद् इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपं ते प्राणिनः इति भावः। पश्यन्ति इति दृशुर्प्रेक्षणे इति परस्मैपदिनः धातोः कर्तरि लट्लकारस्य प्रथमपुरुषस्य बहुवचनान्तं रूपम् अवलोकयन्ति इति भावः। कीनाशम् इति अकारान्तपुंलिङ्गस्य कीनाश इति शब्दस्य द्वितीया विभक्तेः एकवचनान्तं रूपं यमम् इति भावः। स्वप्ने इति अकारान्तपुंलिङ्गस्य स्वप्न इति शब्दस्य सप्तमी विभक्तेः एकवचनान्तं रूपं निद्रायाम् इति भावः। अमलमूर्तयः इति इकारान्तपुंलिङ्गस्य अमलमूर्ति इति शब्दस्य प्रथमाविभक्तेः बहुवचनान्तं रूपं शुद्धान्तःकरणाः इति भावः। अन्वयः किञ्च इह कलौ ये जीवाः त्वदन्विताः भविष्यन्ति ते पापिनः अपि निर्भयं कृष्णमन्दिरं गमिष्यन्ति येषां चित्ते
प्रेमरूपिणी भक्तिः सर्वदा वसेत् अमलमूर्तयः ते स्वप्ने अपि कीनाशं न पश्यन्ति। भावार्थः अस्मिन् कलियुगे ये जीवाः भक्तिभावेन युक्ताः भविष्यन्ति ते पापिनः सन्तोपि सर्वविधभयात् रहितं भगवतः श्रीकृष्णस्य लोकं गमिष्यन्ति। येषां हृदये निरन्तरं प्रेमरूपिणी भक्तिः निवासं कुर्यात् ते शुद्धान्तःकरणाः प्राणिनः स्वप्नेऽपि यमं न पश्यन्ति। भावार्थ इस कलयुग में जो जीव भक्तिभाव से युक्त होंगे वे पापी होने पर भी सभी प्रकार के भयों से रहित भगवान श्री कृष्ण के लोक में जाएंगे। जिनके हृदय में निरंतर प्रेम रूपिणी भक्ति निवास करती है वे शुद्ध अंतःकरण वाले लोग स्वप्न में भी यमराज को नहीं देखते हैं। अस्मिन् पाठे वयं त्रयोदशं, चतुर्दशं, पंचदशं, षोडशं च श्लोकं पठितवन्तः। अग्रिमे पाठे सप्तदशं, अष्टादशं, एकोनविंशं, विंशं च श्लोकं पठिष्यामः। इयं भगवतः श्रीहरेः वाङ्मयी मूर्तिः, अतः अस्याः पूजा अपि वाङ्मयी एव भवेत् इति हेतोः अयम् उपक्रमः संकल्पितः वर्तते। भगवतः अस्यां वाङ्मयपूजायां सर्वेऽपि हरिभक्ताः संलग्नाः भवेयुः। शान्तिमन्त्रं वदामः। सर्वे भवन्तु सुखिनः, सर्वे सन्तु निरामयाः, सर्वे भद्राणि पश्यन्तु, मा कश्चित् दुःखभाग् भवेत्। ॐ शान्ति शान्ति शान्तिः।